Hare Krishna, Dhanat Pranam. My name is Aditya Sham. I'm studying in 7th class and today I'm going to recite 15th chapter of Bhagavad Gita. Sri Bhagavanuvacha Urdhvamoolam Adha Shakam Ashwattham Prahuravyayam Chandamsi Yasya Parnani Yastam Veda Saveda अधश्चोर्ध्वम् प्रसृतस्तस्य शाखा गुणः प्रवद्धा विषः प्रवल्लः अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके रूपमस्य ततो फलप्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरुतमूलम् आसङ्गशास्त्रेण हृदेन चित्वा यथा पदं तत् परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्तिः प्रसृता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामः द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैर् गच्छन्ति यं मूढपदमव्ययं न तत्पाशयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूता सनातनः मम शस्तानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद् अवाप्नोति यच्चापि कृतमितीश्वरः गृहीत्वा एतानि संयाति वायुर्गन्धमिव स्यात् श्रोत्रं चक्षुस्पर्शनं च रसनं ग्रहणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रमन्तं स्थितं वापि भुञ्जानं वगुणव्यतं विमुदानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्ति आत्मनि अवस्थितं यतन्तोऽपि यत्कृतात्मनो नैनं पश्यन्त्यचेतसा यदादित्यगतं तेजो जगद्भाषयतेऽखिलं यच्चन्द्रांसि यच्चग्नौ तत्तेजो विधिमामकम् गामाविश्य च भूतानि धरायामि अहमोजसा पन् पुष्णामि चौदसिद्धि सर्वा सोम भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानः संयुक्ता पचामि अन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनं च वेदस्य सर्वैरहमेव वेद्य वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरश्चक्षर एव च क्षरः सर्वाणि भूतानि कुतस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत उदारतः यो लोकत्रयमाविश्य बिभाति अव्यय ईश्वरः यस्मत्क्षरमतीतोऽहम् अक्षरदपि चोत्तमः अतोऽस्मि लोकवेदे च प्रथितः पुरुषोत्तमः यो मामेव असमूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वान् भावन् भारत इति गुह्यतमं तमं शास्त्रम् इदं मुक्तं मया नघः एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यः च भारतः हरे कृष्ण।